श्रीमन्नारायणीयं दशकम् 50 वत्सासुर बकासुरयोः वदः वत्सासुरनिन् वदमुं बकासुरनिन् वदमुं श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द तरलमधुकृद्वृन्दे बृन्दावने तमनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसको देव श्रीमन्विचेरितधारयन् गवलमुरलीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत्सम्पूरितं तरुवल्लरी सलिलधरणी गोत्रक्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विच्चायतोऽस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रतीक्ष्यमुदीक्षितं तमत चरणे बिभ्रत् विभ्रामयन्मुहुरुच्चकैः कुखचनमहावृक्षे चिक्षेपित क्षतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्णक्षोणीरुकक्षतकानने दिवि परिमिलद्बृन्दारकाकुसुमोत्करैः शिरसि भवतो हर्षाद् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन्यूर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सकेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षामासुर्बकं खलु विस्मृतं क्षितिधरगरुच्चेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिलनिगिलन्नग्निप्रख्यं पुनर्धृतमुद्वमन् दलयितुमगात्रोट्या कोट्या तदाशु भवान् विभो कलजनभिदा चुञ्चुश्चञ्चु प्रगृह्य ददारतं सपदि सहजां सन्द्रष्टुं वामृतां खलु पूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दं बृन्दावनात् गृहमय्यताः ललितमुरलीनादं दूरान् निशम्य वधूजनैः त्वरितमुपगम्य राधारूढ मोदमुदीक्षितः जनितजननी नन्दानन्दः समीरणमन्दिर प्रथितवसते शौरे दूरीकुरुष्व ममामयान्। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।